ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ ಇದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಭಾನುವಾರ ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳ್ತಿದ್ದೇನೆಂದ್ರೆ ಸಾಮಾನ್ಯವಾಗಿ ಒಂದು ದಿನದಲ್ಲಿ ಎರಡು ಯೋಗಗಳು ಬರ್ತವೆ ಆದ್ರೆ ಈ ಭಾನುವಾರದ ದಿನ ಮೂರು ಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ ಆ ಯೋಗಗಳ ಹೆಸರು ಧ್ರುವ ಯೋಗ ವ್ಯಾಘಾತ ಯೋಗ ಮತ್ತು ಹರ್ಷಣ ಯೋಗ ಈಗ ಕಾರ್ತಿಕ ಮಾಸ ನಡೆಯುತ್ತಿರುವುದರಿಂದ ಇವತ್ತು ನಾನು ಶ್ರೀ ಸೂರ್ಯನಾರಾಯಣ ದೇವರ ಮಂತ್ರವನ್ನು ಜಪಿಸಿದ್ದೇನೆ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪ್ರತಿ ಭಾನುವಾರ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದ್ರೆ ಕೈ ಹಾಕಿದ ಕೆಲಸದಲ್ಲೆಲ್ಲ ಗೆಲುವು ಸಿಗುತ್ತದೆ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ನಾಶವಾಗುತ್ತದೆ ಭಯ ದೂರವಾಗುತ್ತದೆ ಅಪಾಯ ಮತ್ತು ಸಂಕಟಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಮಾನಸಿಕ ಚಿಂತೆ ದೂರವಾಗ್ತದೆ ಪಾಪನಾಶವಾಗ್ತದೆ ಆರೋಗ್ಯ ವೃದ್ಧಿ ಮತ್ತು ರೋಗಗಳು ಬರದೇ ಇರುವ ಹಾಗೆ ಈ ಮಂತ್ರ ನೋಡ್ಕೊಳ್ತದೆ ಧ್ರುವ ಯೋಗದಿಂದ ಸಮೃದ್ಧಿ ಹಾಗೂ ದೀರ್ಘಾಯುಷ್ಯ ದೊರೆಯುತ್ತದೆ ವ್ಯಾಘಾತ ಯೋಗದಿಂದ ನಾಯಕತ್ವದ ಗುಣ ಹಾಗೂ ಚುರುಕು ಬುದ್ಧಿ ಬರ್ತದೆ ಮತ್ತು ಹರ್ಷಣ ಯೋಗದಿಂದ ಪ್ರಸನ್ನತೆ ದೊರೆಯುತ್ತದೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಇದರಲ್ಲಿ ಗೋವಿಂದ ದೇವರ ಇನ್ನೊಂದು ಹೆಸರು ಏನು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಅಡಿ ಎಲ್ಲವೂ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಜಿ ಎನ್ ಶೆಟ್ಟಿ ಜಿ ಎನ್ ಶೆಟ್ಟಿ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಸೂರ್ಯ ದೇವರು ಎಲ್ಲಿ ವಾಸಿಸುತ್ತಾರೆ ಏ ಸತ್ಯಲೋಕದಲ್ಲಿ ಬಿ ವೈಕುಂಠದಲ್ಲಿ ಸಿ ಕೈಲಾಸದಲ್ಲಿ ಡಿ ಸೂರ್ಯಮಂಡಲದಲ್ಲಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಸೂರ್ಯ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ನಮೋ ಸೂರ್ಯದೇವಾಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಆನ್ಲೈನ್ ನಿಂದ ಅಗರ್ಬತ್ತಿಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರ್ಬತ್ತಿಯನ್ನು ಖರೀದಿಸಬಹುದು ಕೃಷ್ಣಾಯ ವಾಸುದೇವಾಯ ಶ್ರೀಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್ ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ ಓಂ ಘಣಿ ಸೂರ್ಯ ಆದಿತ್ಯ ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ ृणिः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं

ॐ ृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ ॐणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ ॐणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्री नमः ॐ ॐणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणिः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ ॐणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं य नमः ॐ गृणिहि सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणिहि सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ ृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ ह्रीं ह्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ घृणीः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः ॐ गृणिः सूर्य आदित्यः ॐ श्रीं श्रीं सूर्याय नमः